भवतु अस्तु सर्वेषां ब्राह्मणादीनां चातुर्वर्ण्यानां च व्याधितो ऋतुभिक्ष अनावृष्टिराजबाधादि सर्वोपद्रवशान्तिरस्तु अस्तु अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीसीतालक्ष्मणहनुमत्समेत श्रीरामचन्द्रस्वामिनः कृपया राजराष्ट्रग्रामयजमानाचार्यादीनां यज्ञकर्तॄणां यजमानानां कैङ्कर्यपराणां सेवितुम् आगतानां भक्तानाम् अस्मिन् देशे प्रान्ते च निवासिनां सर्वासां प्रजानां सर्वेषां प्राणिनां च समस्तमङ्गलावाप्तिर्भूयादिति भवन्तो महान्तोऽनुगृह्णन्तु अस्तु सुवृष्टिः सुभिक्षो भवतु अस्तु अयं देशः निरुपद्रवोऽस्तु अस्तु राजा धार्मिको विजयी भवतु अस्तु स्वस्ति सर्वेषां समस्तसन्मङ्गलानि सन्तु अस्तु सर्वे जनाः सुखिनो भवन्तु अस्तु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीगाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु कालेव ऋतुजलवर्णिनः पृथिवीस्य धारिणी देशायं च वर्णिनः ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धना कारणी आर्यभजनः श्रीरङ्गयतो श्रीरङ्ग श्रीश्वरधनयज्ञ भगवान् की ओम् स्वस्ति हे देवदेवोत्तम देवता सार्वभौम श्रीमदखिलाण्डकोटिब्रह्माण्डनायक वेदवेदान्तवेद्य पुराणपुरुषोत्तम श्रीसीतालक्ष्मणहनुमत्समेत श्रीरामचन्द्रस्वामिन् भवत्कृपया श्रीमद्वेदमार्गप्रतिष्ठापनाचार्य उभयवेदान्तप्रवर्तकाचार्य श्रीमत्परमहंसपरिव्राजकाचार्याणां श्री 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 त्रिदण्डचिन श्रीमन्नारायण रामानुजीर्स्वामि श्रीचरणानां मङ्गलाशासनपूर्वकं लोककल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं देशक्षेमार्थं सर्वामयनिवारणार्थं सर्वसम्पत्समृद्ध्यर्थम् आचार्यकैङ्कर्यरूपेण सङ्कल्पित अष्टोत्तरशतदिव्यदेशतत्तं भगवन्मूर्तिप्रतिष्ठायुत श्रीभगवद्रामानुज सुवर्णमूर्तिप्रतिष्ठापूर्वक द्वादशेष्टिसहितद्वादशाह्निक द्वादशेष्टिसहितश्रीमदष्टाक्षरीकोटिहवनमन्त्रपूर्वक पञ्चत्रिंशदुत्तरसहस्रगुण्डात्मक श्रीलक्ष्मीनारायण महायागकर्मणेऽद्य तृतीयदिवसे सायङ्काले सायमाराधना परिपूर्णता सिद्ध्यर्थं वेद प्रबन्धादि अवधारणा